चक्रना गुणगणा कैताना वेपार वांछितपूरे दुरहरे वंदो वारमवार सिद्धचक्र आराधना पूरे वांछितकोट सिद्धचक्र मुझ मन बस्यो विनय कहे कर जोड़ यस्य प्रभावात् विजयो जगत्यां सप्तांगराज्यं भुवि भूरि भाग्यं परत्र देवेन्द्र नरेन्द्र स्यात् तत्सिद्धचक्रं विदधातु सिद्धिम् अरहन्तो भगवन्त इन्द्रमहिताम् सिद्धाश्च सिद्धिस्थिताः आचार्याचितशासनोन्नतिकराः पूज्या उपाध्यायका श्रीसिद्धान्तसुपाठका मुनिवरा रत्नात्रयाराधका पञ्चैते परमेष्टिना प्रतिदिनं कुर्वन्तु वो मङ्गलं सकलमङ्गलपरमकमला केलिमञ्जुलमन्दिरं भवकोटिसञ्चितपापनाशन नमो नवपद अरिहन्त सेत सुरेश वाचक साधु दर्शन सुखकरं वरज्ञान पद चारित्र तपये नमो नवपद जयकरम् श्री सिद्ध चक्र पसाय संकट आपदानासे सवे वैविस्तरे सुख मनोवांछित नमो नवपद जयकरम् तोभ्यं नमः श्री भुवनादिहराय नाथ तोभ्यं नमः क्षितिकरा फलभूषणाय तोभ्यं नमः श्रीजगता परमेश्वराय तोभ्यं नमो जिनभवोदधिशोषणाय चत्वारि मङ्गलम् हरियन्तामङ्गलं सीतामङ्गलं साहुमङ्गलं केवलिपन्नतो नमो मङ्गलं चत्वारि लघुत्तम हरियन्ता लघुत्तम सीता लघुत्तम साहु लघुत्तम केवलिपन्नतो नमो लघुत्तम चत्वारि शरणं प्रवचामि हरियन्ते शरणं प्रवचामि सीते शरणं प्रवचामि साहु शरणं प्रवचामि केवलिपन्नतं नमः शरणं प्रवचामि ॐ ह्रीं नमो हरिहन्ताय ॐ ह्रीं नमो सीताय ॐ ह्रीं नमो आयर्याण ॐ ह्रीं नमो वचाय ॐ ह्रीं नमो लोये समसाहुण ॐ ह्रीं श्री सिद्धचक्राय नमः ॐ ह्रीं नमो हरिहन्ताय ॐ ह्रीं नमो सीताय ॐ ह्रीं नमो आयर्याण ॐ ह्रीं नमो वचाय ॐ ह्रीं नमो लोये समसाहुण ॐ ह्रीं श्री सिद्धचक्राय नमः ॐ ह्रीं नमो हरिहन्ताय ॐ ह्रीं नमो सीताय ॐ ह्रीं नमो आयर्याण ॐ ह्रीं नमो वचाय ॐ ह्रीं नमो लोये समसाहुण ॐ
परमेष्टि नमस्कारं सारं नव पदात्मकम् आत्मरक्षाकरं वज्र पञ्चनाभं स्मराम्यहम् ॐ नमो हरिहन्ताणं शिरस्कं शिरसे स्थितम् ॐ नमो सिद्धाणं मुखे मुखपटं वरम् ॐ नमो आयर्याणं अङ्गरक्षातिशायिनी ॐ नमो भुवजायाणं आयुधं हस्तयोधरम् ॐ नमो लोहितवसाहुणं मोचके पादयोशुरे तेजो पञ्चनमोकारो शीलावज्रमयितले सर्वाभावप्रणाशनो वक्रो वज्रमयो वहि मङ्गलानं च सर्वेशे कादिरङ्गरखादिकं स्वाहन्तं च पदं ज्ञेयं परमं भूरि मङ्गलम् वक्रोपरिवज्रमयं पिधानं देहरक्षणे महाप्रभावरक्षेयं शूद्रोपद्रवनाशिनी परमेष्टि पदोद्भूता कथिता पूर्वसूरिभिः यश्चैवं कुरुते रक्षां परमेष्टि पालयि सदा तस्य न स्यात्वयं व्याधि राधिश्चापि कदाचन वासक्षेप लेजो અને ચારે બાજુ ભૂમિ ઉપર વાસક્ષેપ કરજો ઓમ ભૂરસી ભૂતધાત્રે સર્વભૂતહિતે ભૂમેશ્વર દેવ કરો કરો મંત્ર સ્નાન બંને હાથમાં ખૂબ ધારણ કરજો ઓમ નમો વિમલ નિર્મલાય સર્વ તીર્થ જલાય પામ પામ વામ વામ જ્વીમ શ્વીમ અશુચિ શુચિર ભવામિ બંને ભુજાઓ પર હાથ મૂકજો ઓમ વિદ્યુત સ્ફુલિંગે મહાવિદ્યે સર્વ કલ્મષમ દહ દહ ડાબા હાથ હૃદય ઉપર રાખજો ઓમ વિમલાય વિમલચિત્તાય જ્વીમ શ્વીમ શીપા ઓમ સ્વાહા સ્વાહા ઓમ પાક્ષી શીપા ઓમ સ્વાહા સ્વાહા ઓમ પાક્ષી શીપા ઓમ સ્વાહા સ્વાહા ઓમ પાક્ષી ક્ષેત્રપાલી ડેરી છે યંત્રમાં એમાં વાસક્ષેપથી પૂજન કરજો ઓમ અત્રસ્થ क्षेत्रपालाय ॐ ह्रीं स्फुटान हतमूलमन्त्र स्वरै परितोष्टि सृष्ट्या यत्रार्धमित्यो जलमार्गबीजं श्रीसिद्धचक्रं तदहं सिद्धालयो देषु विदेषु सम्यक् ज्ञानचारित्रतपावनानि साध्यन्तबीजानि जयन्ति यत्र सानाहतं यत्र दलेषु वर्गा
स्तब्धं निविष्टं च तदन्तरेषु सप्ताक्षरोरा ज्योतिमन्त्रराज श्रीसिद्धचक्रं तदहं नमामि अनाहतव्याप्तदिगश्चकेय सल्लब्धिसिद्धर्षिपदावलीनं त्रिपङ्क्तिविसृष्टितया परितं श्रीसिद्धचक्रं त्रिरेकमाया परिवेष्टितं यत् जयाद्यधिष्ठायकसेव्यमानं नीराजकेसद्गुरुपादुकातं श्रीसिद्धचक्रं तदहं नमामि मूलाग्रहं कण्ठनिधिं च पार्श्वद्वयस्तयक्षादिगणं गुणग्नै यध्यायते श्री अनशैकरूपं श्रीसिद्धचक्रं सद्वास्तबीजं स्फुटबीजवीरं सबीजदिक्पालमदं गृह्णायत् भूमण्डले समभीष्टदायि श्रीसिद्धचक्रं यत्रार्चिते यत्र नमस्कृते च यत्र स्तुते यत्र नमस्कृते च जनमनोवाञ्छितमाप्नुवन्ति श्रीसिद्धचक्रं तदहं नमामि इत्यर्पितस्वमणिध्रुवो ध्यतप्रभावपटलं शिवप्रदम् अर्हदादिसमलं कृतं पदे શ્રીમદમસ્તુ નમઃ શ્રીએ। હવે સિદ્ધચક્રના અધિષ્ઠાયક દેવી દેવતાઓ છે એમને આહ્વાન વગેરેની મુદ્રાઓ આપણે સૌથી પહેલા આહ્વાન મુદ્રા ધારણ કરજો અને એમાં અનામિકા એટલે પૂજાની આદિના ક્રિયા ઉપર અંગૂઠાને સ્થાપન કરજો। શ્રી અર્હદાદિસમલંકૃત સિદ્ધચક્રા ईशायका विमलवाहन मुख्यदेव देव्यश्च निर्मलदृशो विघ्नाग्रहश्च सर्वे समावतरता धृतमुत्सवेत्रम् ॐ ह्रां ह्रीं ह्रौं रैं ह्रौं रः अस्या उषसित परमेष्ठिनः अत्र अवतरत संवाउषट् नमस्ते परमेष्ठिभ्यः। स्थापन मुद्रा श्री अर्हदादिसमलंकृत सिद्धचक्रा ईशायका विमलवाहन मुख्यदेव देव्यश्च निर्मलदृशो विघ्नाग्रहश्च सर्वे तिष्ठत सुखेन निजासनेषु ॐ ह्रां ह्रीं ह्रौं रैं ह्रौं रः अस्या उषसित परमेष्ठिनः अत्र तिष्ठतः ठः ठः नमः सिद्ध परमेष्ठिभ्यः। सन्निधान मुद्रा श्री अर्हदादिसमलंकृत सिद्धचक्रा ईशायका विमलवाहन मुख्यदेव देव्यश्च निर्मलदृशो विघ्नाग्रहश्च सर्वेऽपि मे भवत सन्निहिता प्रमोदा ॐ ह्रां ह्रीं ह्रौं रैं ह्रौं रः अस्या उषा सिद्ध परमेष्ठिनः मम सन्निहिता भवता भवता वा षट् नमः सिद्ध परमेष्ठिभ्यः। सन्निबद्ध मुद्रा श्री अर्हदादिसमलंकृत सिद्धचक्रा ईशायका विमलवाहन मुख्यदेव देव्यश्च निर्मलदृशो विघ्नाग्रहश्च स्थातव्यमेव यजनावधिरत्र सर्वै ॐ ह्रां ह्रीं ह्रौं रैं ह्रौं रः अस्या उषा
सिद्ध परमेश्वरिनः पूजां यावत् अत्रैव स्थातव्यं। नमः सिद्ध परमेश्वरीभ्यः। अवगुण्ठन मुद्रा। श्री अर्हतादि समलंकृत सिद्ध चक्र धिष्ठायका विमल वाहन मुख्य देव देव्यश्च निर्मल दश विघ्नाग्रहश्च सर्वे भवन्तु परदेह भृतामदस्य। ओम राम ह्रीं ह्रों रैं ह्रौं रहस्य उषा सिद्ध परमेश्वर परेशान दृश्य भवता भवता फट। नमस्ते परमेश्वरीभ्यः। चली अंजलि मुद्रा। श्री अर्हतादि समलंकृत सिद्ध चक्र धिष्ठायका विमल वाहन मुख्य देव देव्यश्च निर्मल दश विघ्नाग्रहश्च पूजां प्रतीक्षत मया विहितां यथावत्। ओम राम ह्रीं ह्रों रैं ह्रौं रहस्य उषा सिद्ध परमेश्वर इमां पूजां प्रतीक्षत नमः सिद्ध परमेश्वरीभ्यः। હવે સિદ્ધ ચક્રનો પ્રાણ એવા નવપદ એ નવપદની આરાધના કરીએ। હરિહંત પદ ત્યાગો એક સેવ પરિવારમાં હરિહંત રૂપી કાર્યે વીર દિનેશ્વર ઉપદિશે સાંભળજો ચિતનારી आत्म जाने आत्मा हृदय गणेश विहारी उत्पन्न सन्नाडमहो मयाणं सप्पाडि हैरासन संधियाणं सदैश्विषणानन्य सज्जनाणं नमो नमो हो सयाजिनाणं। आत्मा वासक शब्द लेजो અને બરાબર સેન્ટરમાં ત્યાં સ્વાહા બોલાય કે પૂજન કરજો। ઓમ રીમ સપ્રાપ્તિ હાર્યાતિશય શાલિભ્ય શ્રી હરભ્યો નમઃ। ઓમ રીમ નમો હરિહંતાણં 27 વખત। करि अतुल आतम बड़ बड़े आंतर विकोनि कंदना गुण गण अनंता जेहना केवे करिय गणायना हरिहंतना शुभ चरण केवल लहि द्रष्टावने सविद्रव्य क्षेत्र कारणं जाने वदा बालोचना तन मन कपिले पायना विहरे जीवायुनि परे वसुधा तले प्रतिबंधना हरिहंतना शुभ चरण जे देव निरमित समवसरणे बेसि देता देशन चौत्रिश अतिशय शोभता पात्रिश गुणवाणी तड़ा हरिहंतना शुभ चरण मार्गोपदेशक गुण भलो व्यसनी सदैव पराधना
કિંજર ભક્તિ ભાવે હર્ષથી કરે અર્ચના જે નામનું સંસ્મરણ દુરિત દૂર કરે ભવ ભવતના હરિહંતના શુભ ચરણમાં કરુણાવતીનું વંદના હરિહંતના શુભ ચરણમાં કરુણાવતીનું વંદના રૂપાતીક સ્વભાવતે કેવલ દર્શનાની હે દાતા નિજ આત્મા ઓરે સિદ્ધ ગુણ માની વીર જીવેશ્વર પરિસે સાંભળ જ્યોતિ કલાની આત્મ ધ્યાને આત્મા સિદ્ધાણમાનંદરવાલયાણાં નમો નમો નંદચૌકયાણાં સંવકકમક્ષયકારયાણાં જમં જરાદુઃખનિવારયાણાં ॐ ह्रीं प्राप्तानन्तचतुष्टयभ्यः श्रीसिद्धेभ्यो नमः ॐ ह्रीं नमो सिद्धाणाम् लोकाग्रभागे श्रीतश्रीता उपरे विराजतं निजपूर्ण केवलज्ञानि लोकालोकने विराजता आनन्दवेदन सुखानुपम लोकतो लभरेशना कविसीदना शुभचरणमा करुणावतीनु वन्दना कविसीदना शुभचरणमा करुणावतीनु वन्दना प्यारा आचार्य जगदा सुज्ञानी पंचदशाने आत्मा आचार्य जोय प्राणी वीर जिनेश्वर उपरिसे सांभर जोचित लाई आत्म ज्ञाने आत्मा विवरे सभी आई सुदीन दोरी कयकोक्तहाणं नमो नमो सूर समपहाणं सदंशनाणं समायराणं अखंड छत्तीस गुणाय राणं ॐ ह्रीं पंचाचार पवित्रेभ्यः श्री सूर्यभ्यो नमः ॐ ह्रीं नमो आयर्याणम् परमेष्ठिना त्रिजा पदे ते स्थान पावन पामता छत्तीस गुणों में भारता षड्सतुगुण निवारता दैताव्रतो ना भार में करता स्वपरनी सारणा आचार्य ना शुभ चरण करुणावतीनु वन्दना आचार्यना शुभ चरणमा करुणावतीनु वन्दना
तपसज्जाय नतः सदा सुततविद्धारणतत्पराणां नमो नमो वायककुञ्जराणां गणस्साधारणसारयाणां सौलक्षणावर्ज्यमन्धराणाम् ॐ ह्रीं शुद्धसिद्धान्तध्यापनप्रवीणेभ्यः श्री उपाध्यायेभ्यो नमः। अर्यंतना नीचे ओम ह्रीं नमो उवशायाणाम्। शासन कणापुध्यानने लीलोनित चेराखता सोके पदे ओते मणि पदे मनावे गुण विनय कणा संसाह्य संजमानं नमो नमो शुद्धदयादमानं त्रिगुप्तिगुप्तान् समाह्यानां मुनीन्दमानन्दपयक्षियाणां ॐ ह्रीं सिद्धिमार्गसाधनसावधानेभ्यः श्री सर्वसाधुभ्यो नमः। ॐ ह्रीं नमो लोय सबसाहुणाम्। तजिमात तात स्वजन संबंधी प्यारा सौ परिवार में माया में ममता न धारी स्वार्थ भरा संसार में परिसाधना एकांत मारे पूर्ण पदनी जंगना हे स्वर्ण समसंवेगाधिका गुणा दर्शन
तस्य रुयलक्षणस्य नमो नमो निर्मलदर्शनस्य निशतनासाय समुखमस्य मूलस्य सुधाम महाधुमस्य ॐ ह्रीं तत्त्वरुचिरूपाय श्री सम्यक् दर्शनाय नमः। ॐ ह्रीं नमो दर्शनस्य मारा प्रभु में क्षेत्र रोप्यो तेजसा जो एक छे श्रद्धा खड़ग जीवी अड़ग मुझ अंतरे हो स्थापना दर्शन करा शुभ चरण कर्म छे अन्नान समोह समोहरस नमो नमो नान दिवाय रस पंचपयार सुधारगस सत्तान संवत पयासगस ओम ह्रीं तत्त्वबोध रूपाय श्री सम्यक् ज्ञानाय नमः। ओम ह्रीं नमो नानस्य कर्म खपामी कातिया केवल लही प्रभु शुभ समय बोले पठानो भूलहि कर्मो अभिक्रातम समय आपे विपद गणधार कर चौद पूर्व सर्जना सद्ज्ञान ना शुभ चरण चरित्र ते आत्मा निज स्वभाव मनम तोरे देश्या सुदर्शनम करो मोह बने नमि हम तोरे वीर जिनेश्वर उपदिशे सांभर जो चितलाई आत्म ज्ञाने आत्मा रुधि मरे सदियाई आराह्य खंडिय सत्यस नमो नमो संयम वीर्यस संभावण संग विवर्ध्यस निवारणदायी समुज्जयस ओम ह्रीं तत्त्वपरिणति रूपाय श्री सम्यक् चरित्राय नमः। ओम ह्रीं नमो चारितस्य
चारित्रमोहविनाशति अविजनसुसंयमपामता लणकुञ्जरस नमो नमो देवतवो भरस अनेकलब्धीन निबन्धरस दुसज्जाय काणस पसाहनस ॐ ह्रीं केवलं निर्जरारूपाय श्री सम्यक् तपसे नमः ॐ ह्रीं नमो तवस तोड़े निकाचित घाति गण कर्मोसणा समुदाय ने अलग-अलग बोलायो इन नियम करशो ओम ह्रीं अष्टवर्गाय ओम ह्रीं अनाहत देवाय ओम ह्रीं सर्वलब्धिपदेभ्यो नमः अनंत लब्धि निधानाय श्री गौतम स्वामिने नमः गण संपत् समृद्धाय श्री सुधर्मा स्वामिने नमः ओम ह्रीं अनंतानंत गुरुपादुकाभ्याम् ओम ह्रीं अरं श्री सिद्धिचक्राधिष्ठायकाय श्री विमलवाहनाय ओम ह्रीं श्री चक्रेश्वर्यै ओम ह्रीं श्री अप्रसिद्ध सिद्धचक्राधिष्ठायकाय ओम ह्रीं अरहं जिन प्रवचनाधिष्ठायकाय श्री गणिपीठक यक्षराज आदि अधिष्ठायकेभ्यः ओम ह्रीं श्री जयादि देवीभ्यः ओम ह्रीं षोडश विद्या देवीभ्यः ओम ह्रीं चतुर्विंशति यक्षेभ्यः ओम ह्रीं चतुर्विंशति यक्षिणीभ्यः ओम ह्रीं चतुर्द्वारपालेभ्यः ओम ह्रीं चतुर्वीरेभ्यः ओम ह्रीं दश दिक्पालेभ्यः ओम ह्रीं नवग्रहेभ्यः ओम ह्रीं नवनिधिभ्यः आत्मा वासक्षेप लेજો અને ડાબી બાજુ વાસક્ષેપ કરજો ભૂતા ભૂમિ ચરાવ્યોમ ચરાસ્તિર્યક્ષરા અવે બલિ પૂજાં પ્રતિચંતો સંતો સંગસ્ય શાંતયે
जीनास्तथा सावधयश्चतुर्धा सत्केवलज्ञा न धनास्त्रिधा च द्विधा मनोकार्ययशोद्धबोधा आहाश्रय सुकोष्ठसात्वी च पदानुसारी धियो द्विधा पूर्वधराधिपाश्च एकादशाङ्गाष्टनिमित्तविज्ञा महर्षय सन्तु सतां शिवाय संस्पर्शनं संश्रवणं समन्ता दास्वादनाघ्राणविलोकनानि सम्भेन संसोततया विदन्ते आमर्षविक्रोणमलखेलजल्ला सर्वौषधिदृष्टिवचो विशाश्च आशीर्षाघोरपराक्रमश्च प्रश्नप्रधान श्रवणमनोवाक् भक्तोर्भयावै क्रियलाब्धिमन्त श्रीचारणव्योमविहारिणश्च महर्षय घृतामृतक्षीरमधुनिधर्म परेशवाणीभिरभिस्रवन्त अक्षीणसंवासमहानसश्च महर्षय सन्तु सतां सुशीततेजो मयताप्तवेश्य विक्रं ततोग्रं च तपश्चरन्त विद्याप्रसिद्धा अणिमादिसिद्धा महर्षय अन्येऽपि ये केचन लाभिमन्तः शेषेजचक्रे गुरुमण्डलस्था ॐ ह्रीं तथाहं नम इत्युपेता महर्षय सन्तु सतां शिवाय महर्षय सन्तु सतां शिवाय ओम आज्ञाहीनं क्रियाहीनं मन्त्रहीनं च यत्कृतं तत्सर्वं कृपया देवा क्षमन्तु परमेश्वर आवाहनं नैव जानामि जनजानामि विसर्जनं पूजाविधिं न जानामि प्रसिद्ध परमेश्वर आत्मवासक्षेप लेજો અને ઊંધી રીતે આખા યંત્ર ઉપર વાસક્ષેપ કરજો શ્રી સિદ્ધ ચક્રાધીષ્ઠાયકા દેવા દેવ્યશ્ચ સ્વસ્થાनं गच्छन्तु गच्छन्तु पुनरागमनाय प्रसिद्धन्तु प्रसिद्धन्तु सर्वमङ्गलमङ्गलं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां जैनं जयति शास्त्रम्